हरि ओम हरि ओम। सर्वे हस्तयोः योजनं कुर्वन्तु। प्रणाम मुद्रायां सरस्वती वंदना। या कुन्देन्दु तुषारहार धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती। निःशेषजाड्यापहा शुक्लां ब्रह्म विचारसार परमा आद्यां जगद्व्यापिनीं वीणा पुस्तकधारिणीमभयदाम् जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीम् पद्मासने संस्थिताम् वन्दे तां परमेश्वरीं भगवतीम्। बुद्धिप्रदां शारदाम्। गीतम्। देववाणीं वेदवाणीं देववाणीं वेदवाणीं मातरं वन्दामहे चिरनवीनां चिरपुराणीं चिरनवीनां चिरपुराणीं सादरं वन्दामहे देववाणीं वेदवाणीं मातरं वन्दामहे दिव्य संस्कृतिरक्षणार्थं तत्परा भुवने भ्रमन्तः लोकजागरणाय सिद्धा संघटन मंत्रं जपन्तः कृतिपरालक्षैकनिष्ठा कृतिपरालक्षैकनिष्ठा भारतं सेवामहे देववाणीं वेदवाणीं मातरं वन्दा
भेदभावनिवारणार्थं बन्धुतामनुभावयेम कर्मणा मनसा च वचसा मातृवन्दनमाचरेम कीर्तिधन पद कामनाभि कीर्तिधन पद कामनाभि विरहिता मोदामहे देववाणीं वेदवाणीं मातरं वन्दामहे संस्कृतेर्विमुखं समाजम् जीवनेन शिक्षयेम मनुकुलादर्शं समन्तात् पालयित्वा दर्शयेम जीवनं संस्कृतहितार्थं जीवनं संस्कृतहितार्थं स्वर्पितं मन्यामहे देववाणीं वेदवाणीं मातरं वन्दामहे वयं साध्यं लक्ष्यमेतत् संस्कृतेन आराधयन्तः त्यागधैर्यसमर्पणेन नवलमितिहासं लिखन्तः जन्मभूमि समर्चनार्थं जन्मभूमि समर्चनार्थं सर्वतः स्पन्दामहे देववाणीं वेदवाणीं मातरं वन्दामहे भारतं सेवामहे विरहिता मोदामहे स्वर्पितं मन्यामहे सर्वतः स्पन्दामहे। धन्यवाद। सर्वे हस्ते क्रियापद कोष्टकं स्वीकुर्वन्तु। एतस्य नाम अस्ति क्रियापद कोष्टकम्। गच्छति, पठति, पतति, तत्र तृतीयः स्तम्भः अस्ति। गच्छतु, भवती आगच्छतु अग्रे, आगच्छतु, भ्रमतु, चलतु, गच्छतु, आगच्छतु, उपविशतु, निवेदनार्थं तु इति प्रत्ययः तत्र योजनीयः।
अतः एकवारम् अहं वदामि, पृष्ठभागे सर्वे वदन्तु। गच्छतु, पठतु, पततु, क्रीडतु, वदतु, पिबतु, लिखतु, नयतु, पश्यतु, भवतु, मिलतु, त्यजतु, खादतु, जानातु, करोतु, शृणोतु, ददातु, प्रेषयतु, प्रक्षालयतु, स्थापयतु, उत्तिष्ठतु, उपविशतु, स्मरतु, आगच्छतु, स्वीकरोतु, आनयतु, गृह्णातु, क्रीणातु, सूचयतु, रोदितु, निन्दतु, इच्छतु, शक्नोतु, आह्वयतु। ह्यस्तन यत्किमपि अस्माभिः पठितं तस्य एकवारं पुनस्मरणं करणीयमस्ति। अतः अत्र पश्यतु, चित्राणि सन्ति, वाक्यानि अपि सन्ति। प्रथमवारं तु भिन्नमासीत्, न करोतु। करोतु। देवः, देवाः, द्वयमपि उच्चारणीयं। देवः, देवाः। अग्रे लेखनी आदौ, अनन्तरं लेखन्यः। कुक्कुटः, कुक्कुटाः। गोलदीपः, चषकः, चषकाः। कृषकः, कृषकाः। अग्रे सन्ति। बालिकाः नमन्ति। इदानीम् अग्रे वदन्तु सर्वे।
सिंहाः बहु दीर्घम उच्चारणं न करणीयम् इति प्रथम दिने मया उक्तम् आसीत्। विसर्गस्य हा इति बहु दीर्घं न करणीयम्। सः ते सः आदित्यः ते आदित्याः। अत्र अद्य गुरुवासरः। श्वः कः वासरः? परश्वः कः वासरः? प्रपरश्वः कः वासरः? अद्य गुरुवासरः। ह्यः कः वासरः? परह्यः कः वासरः? प्रपरह्यः कः वासरः? अवशिष्टं वीडियो अस्ति। वीडियो अस्ति। चलति वा? वीडियो चलेगा? ये पहले दूसरा वाला। ये पहले, हाँ।
अत्र बहु मन्दं चलति, अतः हस्ते पत्रकं स्वीकरोतु। विंशतिः, एकविंशतिः, द्वाविंशतिः, त्रयोविंशतिः, चतुर्विंशतिः, पंचविंशतिः, षड्विंशतिः, सप्तविंशतिः, अष्टाविंशतिः, नवविंशतिः, त्रिंशत्, एकत्रिंशत्, द्वात्रिंशत्, त्रयस्त्रिंशत्, चतुस्त्रिंशत्, पंचत्रिंशत्, षड्त्रिंशत्, षट्त्रिंशत्, सप्तत्रिंशत्, अष्टात्रिंशत्, नवत्रिंशत्, चत्वारिंशत्, एकचत्वारिंशत्, द्विचत्वारिंशत्, त्रिचत्वारिंशत्, चतुश्चत्वारिंशत्, पंचचत्वारिंशत्, षट्चत्वारिंशत्, सप्तचत्वारिंशत्, अष्टचत्वारिंशत्, नवचत्वारिंशत्, पंचाशत्, एकपंचाशत्, द्विपंचाशत्, त्रिपंचाशत्, चतुष्पंचाशत्, पंचपंचाशत्, षट्पंचाशत्, सप्तपंचाशत्, अष्टपंचाशत्, नवपंचाशत्, षष्ठिः, एकषष्ठिः, द्विषष्ठिः, त्रिषष्ठिः, चतुष्षष्ठिः, षष्ठिः, पंचषष्ठिः, षट्षष्ठिः, सप्तषष्ठिः, अष्टषष्ठिः, नवषष्ठिः, सप्ततिः, एकसप्ततिः, सप्ततिः, त्रिसप्ततिः, चतुस्सप्ततिः, पंचसप्ततिः, षट्सप्ततिः, सप्तसप्ततिः, अष्टसप्ततिः, नवसप्ततिः, अशीतिः। अहं पश्यामि। अहं किं पश्यामि? अहं व्यजनं पश्यामि। अहं आसन्नं पश्यामि। अहं जवनिकां पश्यामि। अहं मूर्तिं पश्यामि। अहं संगणकं पश्यामि। अहं द्वारं पश्यामि। अहं फलकं पश्यामि। अहं पिण्डं पश्यामि।
अतः द्वितीय विभक्तेः प्रयोगः मया कृतः। तस्य अभ्यासः अद्य करणीयः। सुरेशः गच्छति। सुरेशः कुत्र गच्छति? कार्यालयं गच्छति। सर्वे वदन्तु सुरेशः कार्यालयं गच्छति। सुरेशः कुत्र गच्छति? इदानीं द्वितीयं वाक्यं सुरेशः कुत्र गच्छति? वित्तकोशं गच्छति। सुरेशः कुत्र गच्छति? सुरेशः कुत्र गच्छति? सुरेशः कुत्र गच्छति? सुरेशः कुत्र गच्छति? बालिका किं पश्यति इति उत्तरं वक्तव्यम्। बालिका किं पश्यति? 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 लता पठति। किं पठति इति उत्तरं वक्तव्यम्। लता गीतां पठति। लता किं पठति? कथां पठति। लता किं पठति? लता कथां पठति। तृतीयम् उत्तरं देयम् इदानीं। लता किं पठति? लता किं पठति? लता किं पठति? लता किं पठति? इसको बंद कर दो। बालकः मार्जनीं नयति। बालकः किं नयति? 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 अद्य सर्वेषां भोजनं जातं। भोजने अहम् ओदनं खादामि। भवन्तः किं किं खादन्ति कृपया वदन्तु। एकः उत्थाय अहं किं खादामि। किम् इति स्थाने स्थालिकायां यत्किमपि भवति तस्य एकस्य नाम स्वीकरणीयम्। अहं रोटिकां खादामि। हाँ, उत्तमम्। अहं करपट्टिकां खादामि। हाँ? करपट्टिका इत्युक्ते किम्? करपट्टिका न रोटिका। हाँ, उत्तमम्। अहं दुग्धं पिबामि। अहं आइस्क्रीम खादामि। हाँ, खादामि। हाँ, हाँ। उपविश्य न वक्तव्यम्, उत्थाय वक्तव्यम्। शोभनम्। अग्रे। अहं रसगोलकं
किं खादति? एतत् किमस्ति? सुपिष्टकम्। अहं मोदकं खादामि। अहं फलं खादामि। पर्याप्तं पर्याप्तं। कृपया लेखनीं ददातु। कृपया लेखनीं ददातु। धन्यवादः। कृपया लेखनीं स्वीकरोतु। यदा निवेदनं करणीयमस्ति तदा कृपया इति शब्दस्य प्रयोगः करणीयः। कारणं वयं द्रव्यं ददातु। कृपया द्रव्यं ददामि। अन्ये वाक्यानि वदन्तु। अन्ये वाक्यानि वदन्तु। कृपया मापिता ददातु। अहम् एकं वस्तुं दर्शयामि। कृपया पुस्तकं ददातु। अहम् एकामेकां वस्तुं दर्शयामि। अनन्तरं वाक्यं वदन्तु सर्वे। दन्तकूर्चः। कृपया दन्तकूर्चं ददातु। दन्तफेनकम्। औषधम्। दर्पणः। अश्वः। गजः। चषकः। जलं न ददामि किम्? जलं ददामि। आवश्यकं वा? आवश्यकं। जलं चषके जलं ददातु। चषके जलं ददातु। महोदयः उपविशति। तस्य पृष्ठतः कः? महोदयस्य पृष्ठतः कः? मम पृष्ठे रविकिरणः अस्ति। रविकिरणः अस्ति। मम पृष्ठतः रविकिरणः अस्ति। मम भवत्याः पृष्ठतः का? मम पृष्ठे पृष्ठतः छात्रा अस्ति। भवान् अग्रे आगच्छतु। अग्रतः आगच्छतु। पृष्ठतः गच्छतु। अग्रतः पृष्ठतः। अन्ते उपविष्टः अस्ति। तस्य पुरतः या पङ्क्ति अस्ति तस्य पुरतः या पङ्क्ति अस्ति तत्र यः उपविष्टः सः उत्तिष्ठतु। भवतः पुरतः कः अस्ति? भवान् अस्ति वा? उत्तिष्ठतु।
भवतः वामतः कः अस्ति? नास्ति। महोदय भवतः नाम किं? मम नाम रविकरण। रविकिरणः वा रविकरणः? करणः। मम वामतः रविकरणः अस्ति। मम दक्षिणतः का अस्ति? सर्वे नाम न जानन्ति। उच्चैः स्वनाम वदतु। भवत्याः नाम किम्? मम नाम वसुधा भट्टराय। वसुधा मम दक्षिणतः अस्ति। मम वामतः रविकरणः अस्ति। मम दक्षिणतः वसुधा अस्ति। भवन्तः सर्वे क्रमेण वदन्तु। भवतः वामतः कः अस्ति? भवतः वामतः कः अस्ति? मम वामतः आदित्यः अस्ति। भवान् वदतु अग्रे। भवतः वामतः पृच्छतु नाम। भवतः नाम किम्? उच्यते करणेन सार्वजनिकरीत्या पृच्छतु। वामतः दीपकः अस्ति। भवान् वदतु। भवतः वामतः रोहितः अस्ति। रोहितः अस्ति। भवत्याः दक्षिणतः का? मम दक्षिणतः आकांक्षा अस्ति। उत्तिष्ठतु। भवत्याः दक्षिणतः का? मम दक्षिणतः छात्रा अस्ति। भवत्याः दक्षिणतः का? मम दक्षिणतः छात्रा अस्ति। महिला अस्ति। सा छात्रा इति उक्तवती। भिन्नं शब्दं योजनीयं। भवतः दक्षिणतः का? कः? दक्षिणतः दक्षिणतः पृष्ठेन तत्त्वधान अस्ति किन्तु वाक्यं सम्यक्। उपरि अंतरिक्षः अस्ति। अंतरिक्षम् अस्ति। अंतरिक्षम् अस्ति। अधः रसातलः अस्ति। रसातलम् अस्ति। उपरि दीप्तः अस्ति। दीपः अस्ति। अधः मम पालिका अस्ति। पृष्ठतः अग्रतः वामतः दक्षिणतः उपरि अधः इति एकमेकं वाक्यं एकेन वक्तव्यम्। एकेन एकं वाक्यं वक्तव्यं। द्वितीयेन द्वितीयं वक्तव्यं। मम दक्षिणतः रामानुजः अस्ति। उत्तमम्। मम वामतः काल्मना अस्ति। मम पुरतः वृत्तिः अस्ति। पुरतः अग्रे भवति। पृष्ठतः इति वक्तव्यमासीत्। उपरि मेघः अस्ति। मेघः अस्ति। उत्तमम्। आकाशः अस्ति। उपरि सत्यलोकम् अस्ति। किं? सत्यलोकः। सप्तलोकाः सन्ति। सप्तलोकाः सन्ति। उपरि विद्युत् दीपम् अस्ति। दीपः अस्ति। मम दक्षिणतः पुरोहितः अस्ति। अधः स्फटिकम् अस्ति। यत् अस्ति तत् त्यजतु। किमपि एकं वाक्यं रचयतु। अधः स्फटिकम्।
स्फटिकं कुत्र अस्ति? मार्बल शिलाखण्डः अस्ति। शिलाखण्ड सर्वे एकस्मिन् समये उपविश्य मां वदन्तु। हाँ आम् इदानीम् अग्रे चलामः। गृहतः मंदिरतः विद्यालयतः वित्तकोशतः आपणतः पुस्तकालयतः वाटिकातः भोजनतः भोजनालयतः गृहतः। इदानीम् एकैकं वाक्यं वक्तव्यं। कुतः कुत्र, कुतः कुत्र, गृहतः बालकः मंदिरं गच्छति। गृहतः बालकः मंदिरं गच्छति। मंदिरतः छात्रः विद्यालयं गच्छति। एकमेकं वाक्यं रचनीयम्। विद्यालयतः बालकः गृहं गच्छति। हाँ विद्यालयतः छात्रः वाटिकां गच्छति। हाँ विद्यालयतः बालकः पुस्तकालयं गच्छति। हाँ विद्यालयतः रमेशः वित्तकोशं गच्छति। अहं पुस्तकालयतः सा वदति भवती वदति एक सार्धं मा वदन्तु। अहं पुस्तकालयतः भोजनालयं गच्छामि। हाँ विद्यालयतः अध्यापिका वित्तकोशं गच्छति। उत्तमम्। आपणतः छात्रः वाटिकां गच्छति। हाँ विद्युत्कोशतः देवदत्तः आपणं गच्छति। विद्यालयतः छात्राः मधुवनं गच्छति। हाँ इदानीं परिवर्तयामः। वाराणसीतः कुत्र कुत्र गच्छन्ति भवन्तः वदन्तु। सर्वदा भवान् मा उत्तिष्ठतु। पृष्ठभागे जनाः सन्ति ते कृपया उत्तिष्ठन्तु। उत्तिष्ठन्तु एकं वाक्यं वदन्तु अन्यथा अग्रे आगत्य उपविशन्तु। ये पृष्ठभागे सन्ति सर्वथा ते अग्रे आगत्य उपविशन्तु। तो औष्णिकं दृष्टं सर्वे आगत्य आगच्छन्तु। अग्रे स्थानमस्ति। आसन्दाः रिक्ताः सन्ति। हाँ वाक्यं वदन्तु वाराणसीतः कुत्र कुत्र गमिष्यन्ति सर्वे। अहं वाराणसीतः जितपुरं दृश्यामि। हाँ अब उच्चैः वदतु। वाराणसीतः केदारनाथं गच्छति। कः? अहं गच्छामि। हाँ ऋषिकेशतः बद्रीनाथं गच्छामि। अहं वाराणसीतः प्रयागं गच्छामि। अहं प्रयागतः हरिद्वारं गच्छामि। अहं अयोध्यातः वृन्दावनं गच्छामि। अहं वाराणसीतः ऋषिकेशं गच्छामि। अहं बद्रीनाथतः वाराणसीम् आगच्छामि।
एते सप्त ककाराः सन्ति। सप्त ककाराः इत्युक्ते प्रश्नार्थकं चिह्नम् अत्र अस्ति। अतः यदि प्रश्नः प्रष्टव्यः तर्हि एतेषां सर्वेषाम् उपयोगः कर्तव्यः। बहुनाम् उपयोगः पूर्वं जातः, इदानीम् अन्तिमम् आदौ पश्यामः। किमर्थम्? ज्ञानार्थं पठामि, आरोग्यार्थं क्रीडामि, अनन्तरं पुरस्कारार्थं प्रतियोगितां गच्छामि, पुरस्कारार्थं ज्ञानार्थं। अतः एकम् एकं वाक्यं तथा वक्तव्यं। किमर्थं? भवान् किमर्थं धावति? आरोग्यार्थं धावामि। एकः उत्थाय उत्तिष्ठतु, अहं प्रश्नं करोमि। अन्यथा भवन्तः प्रश्नं कुर्वन्तु, अहम् उत्तरं ददामि। अनन्तरम् आदौ तु अहं प्रश्नं करोमि। भवान् किमर्थं भोजनं करोति? उदरितृप्ततः भोजनं करोमि। पिपासा अस्ति, जलं पिबति, अतः पिपासा शान्तं कर्तुं दीर्घं भविष्यति। किमर्थम् इति शब्दस्य प्रयोगः करणीयः। लेखनार्थं उपविशामि, लेखनार्थम् आसन्दे उपविशामि। तादृशं वाक्यं रचनीयम्। किमर्थं? पूजनार्थं मन्दिरं गच्छामि। प्रतिदिनं वा? अहं निद्रार्थं शयनं करोमि। किमर्थं? किमर्थं? पठनार्थं विद्यालयं गच्छामि। दर्शनार्थं देवालयं गच्छामि। अहं पठनार्थं पुस्तकालयं गच्छामि। अत्र अहं संस्कृतं स्वल्पं जानामि। एतावत् दीर्घं न। अत्र क्रियापदानि सन्ति, अतः तेषां प्रयोगः करणीयः। दृष्ट्वा एकमेकं क्रियापदं द्रष्टव्यम्। इति मिलति इति अस्ति, मेलनार्थं नगरं गच्छामि। अतः सर्वे एकमेकं क्रियापदम् उपयुज्य वाक्यं रचयन्तु। श्रवणार्थं भाषणं, क्षम्यता, प्रक्षालनार्थं गृहं गच्छामि।
एकमेकं क्रियापदं स्वीकृत्य वाक्यं रचयन्तु। अहं शान्त्यर्थं मन्दिरं गच्छामि। शान्त्यर्थं मन्दिरं गच्छामि। आनन्दार्थं यज्ञं करोमि। अहम आनंदार्थम मयूरम नयामि। अहम् अस्ति चेत् नयामि। अहं लेखनार्थं लिखामि। मनोरञ्जनार्थं दूरदर्शनं पश्यामि। शीघ्रं शीघ्रं वदतु, अहमेव वदन्नस्मि। एषा पूजार्थं मन्दिरं गच्छति। नहीं, दृष्ट्यर्थं न भवति। अहम दानार्थं दीक्षां ददामि। अहं ज्ञानार्थं विद्यालयं गच्छामि। अहं खादनार्थं आपणं गच्छामि। अहं भोजनार्थं पाकशालां गच्छामि। अहं स्नानार्थं गंगायां गच्छामि। अहं धनार्थं वित्तकोशं गच्छामि। गंगायां न, गंगां। स्नानार्थं नदीं गच्छामि। तो इदानीं किम् इति प्रश्नस्य उत्तराणि अग्रे दातव्यानि सन्ति। किं किं कुत्र कति कदा कुतः इति सर्वेषां प्रश्नानाम् उत्तराणि प्रश्नः करणीयः, उत्तरं दातव्यम्। अतः प्रतियोगिता भविष्यति। एकः भागः प्रश्नं करिष्यति, अपरः भागः उत्तरं वदिष्यति। तस्मात् पूर्वम् एकं गीतं सिद्धतां कुर्वन्तु। अहं गीतं गायामि। सर्वेषां हस्ते पत्रकमस्ति गीतस्य। अवनितलं पुनरवतीर्णा स्यात्। अवनितलं पुनरवतीर्णा स्यात्। संस्कृत गंगाधारा धीर भगीरथ वंशोऽस्माकम् वयं तु कृत निर्धारा। वयं तु कृत निर्धारा। दृश्यते? निपततु पंडित हर शिरसि प्रवहतु नित्यमिदं वचसि। प्रविशतु वैयाकरणमुखम् पुनरपि वहता जनमनसि। पुत्र सहस्रं समुद्धृतं स्यात्। दीर्घं गायनं करणीयमस्ति, अतः किञ्चित् स्थगयन्तु। पूर्णं श्रुत्वा अनन्तरम् अनुकरणं कुर्वन्तु। पुत्र सहस्रं समुद्धृतं स्यात्। बहु शीघ्रता अस्ति। पुत्र सहस्रं समुद्धृतं
स्यात् यान्तु च जन्म विकारा धीर भगीरथ वंशोऽस्माकम् वयं तु कृत निर्धारा वयं तु कृत निर्धारा ग्रामं ग्रामं गच्छामः संस्कृत शिक्षां यच्छामः सर्वेषामपि तृप्तिहितार्थं स्वक्लेशं न हि गणयेम कृते प्रयत्ने किं न लभेत कृते प्रयत्ने किं न लभेत एवं सन्ति विचारा अत्र धैर्यं न धरन्ति भवन्तः कृते प्रयत्ने किं न लभेत पूर्णं भवतु अनन्तरम् आरम्भं कुर्वन्तु यदा हस्तम् अधः करिष्यामि तदा तावत्पर्यन्तं मुखात् शब्दं न निस्सरेत् कृते प्रयत्ने किं न लभेत कृते प्रयत्ने किं न लभेत एवं सन्ति विचारा धीर भगीरथ वंशोऽस्माकम् वयं तु कृत निर्धारा वयं तु कृत निर्धारा या माता संस्कृति मूला यस्या व्याप्तिः सुविशाला वाङ्मय रूपा सा भवतु लसतु चिरं सा वाङ्माला सुरवाणीं जनवाणीं कर्तुम् सुरवाणीं जनवाणीं कर्तुं यतामहे कृतिशूरा धीर भगीरथ वंशोऽस्माकम् वयं तु कृत निर्धारा वयं तु कृत निर्धारा अवनितलं पुनरवतीर्णास्य इदानीम् एकैक वाक्यं वक्तव्यं सप्तवाक्यानि कः वदति पश्यामि कस्य धैर्यं भवति
हाँ नहीं प्रश्न करणीय हाँ जाता प्रश्न जाता अग्रिम न न न भवान न तत्तु जातम द्वितीयम कुत्र गच्छति भवान कुत्र गच्छति आप कहां से आ रहे हैं? कुतः भवान कुतः आगच्छति कुत्र गच्छति भवान कुत्र गच्छति भवान कुत्र गच्छति भवान कति वादने उत्तिष्ठति भवान कति वादने उत्तिष्ठति भवान कदा भोजनं करोति भवान कुतः आगच्छति भवान भवान कथम अस्ति भवान कथम अस्ति भवान किमर्थम आगच्छति अन्यः हाँ नाम किं तदेव वक्तव्यमिति न भिन्नं वाक्यं वदतु भवत्याः नाम किं अच्छा भवत्याः कुत्र गच्छसि भवती भवती कुत्र गच्छति हाँ भवती कति संख्येषु सन्ति संख्यायां कति बालिकाः सन्ति कति बालिकाः सन्ति कदा भवती भोजनं करोति ठीक है हाँ पुनः तानि वाक्यानि एव उच्चारणीयानि इति नास्ति भोजनं तु तदैव अस्ति कदा भवान् भवती कदा पठसि भवती कुतः समागतः समागता समागता भवती आरोग्यं कथं ने भवत्याः आरोग्यं भवत्याः स्वास्थ्यं कथम् अस्ति आरोग्यमेव भवत्याः आरोग्यं कथम् अस्ति भवत्याः किमर्थं भवती किमर्थं भवती किमर्थं रोदिति वैदिक विज्ञान केंद्रे आगच्छति केंद्रम आगच्छति अन्य सः पृष्ठभागे पितु नाम के नाम इति एव प्रश्नः अस्ति वा भवता कुत्र अस्ति नहीं भवान भवान कुत्र अस्ति भवती कति पुस्तकानि सन्ति नहीं उत्पीठिकायां कति वस्तूनि सन्ति उत्पीठिकायां कति वस्तूनि सन्ति भवान कदा उत्तिष्ठति भवान कुत्र गच्छति कुतः आगच्छति भवान कुतः आगच्छति कुत्र गच्छति कुतः आगच्छति भवान कथं वदति भवान किमर्थं खादति हाँ इदानीं वदतु भवान कुत्र निवसति संख्याः कति सन्ति भवान कदा धावति भवान कुत्र गच्छति भवान कथम् आगच्छति भवान किमर्थं करोति हम अत्र वामपक्षतः शीघ्रं शीघ्रं धैर्यं करणीयं यदि त्रुटिः भवति तर्हि अहमस्मि
वदतु। भवान् किं कार्यं करोति? आम्। भवान् कुत्र अस्ति? भवान् कतिवादने देवालये गच्छति? देवालयं गच्छति। भवान् कदा विद्यालये आगतवान्? कदा विद्यालये आगतवान्? विद्यालयम् आगतवान्। विद्यालयम् आगतवान्। भवान् कुतः कुतः विद्यालयं प्राप्नोति? गृहतः विद्यालयम् आगच्छति। कुतः आगच्छति? गृहतः आगच्छति इति उत्तरम्। अतः कुतः आगच्छति इति प्रश्नः। विद्यालये आगच्छामि। कुतः मन्दिरम् आगच्छति? कुतः काशीम् आगच्छति? नहीं, उत्तरं न देयं, प्रश्नार्थकं वाक्यं रचनीयम्। भवान् कथं पश्यति? भवान् क्रीडां किमर्थं करोति? किमर्थं क्रीडति? अस्तु, इदानीम् उपविशतु। अहं वदामि, भवन्तः शीघ्रं वदन्तु। शीघ्रं। अहं मंदं चलामि। अहं शीघ्रं धावनं न करोमि। वाक्यस्य पुनरुच्चारणं न करणीयमस्ति। भेदः ज्ञातव्यः। शीघ्रं मंदम्। अहं शीघ्रं न वदामि। वदामि। तो शीघ्रं मंदम् इति शब्दद्वयं योजयित्वा वाक्यस्य रचना करणीया। वाक्यद्वयं वक्तव्यम्। पृष्ठतः आरम्भः। यैः मुखं न उद्घाटितम् एतावत्पर्यन्तं ये परस्परं जल्पयन्ति ते कृपया उत्तिष्ठन्तु। वाक्यानि वदन्तु। अहं शीघ्रं विद्यालयं गच्छामि। द्विचक्रिकां चालयामि। अहं मन्दं भोजनं करोमि। पृष्ठभागे कः केन हस्तः उपरि कृतः? शीघ्रम् आगच्छतु। त्वम् आगच्छतु न भवतु, भवान् आगच्छतु। शीघ्रं वदन्तु। अहं शीघ्रम् आपणं गच्छामि। मन्दमपि वदतु। द्वितीयं वाक्यमपि वदतु। अहं मन्दं विद्यालयं गच्छामि। अहं मन्दं जलं पिबामि। अहं मन्दं गृहम् आगच्छामि। अहं शीघ्रं विद्यालये गच्छामि। अहं शीघ्रं हसामि। शीघ्रं हसामि। शीघ्रं हसामि। अहं शनैः भोजनं करोमि। अहं मन्दं गीतं गायामि। शनैः मन्दम् इति। अहं शीघ्रं ग्रामं गच्छामि। अहं शीघ्रं भोजनं खादामि। अहं मन्दं जलं पिबामि। पर्याप्तम्। अग्रे उच्चैः वदतु। भवान् नीचैः वदतु। उच्चैः वदतु। अहम् उच्चैः वदामि। अहं नीचैः वदामि।
अतः उच्चैः नीचैः इति शब्दद्वयस्य प्रयोगं कृत्वा वाक्यद्वयं रचयति। अहम उच्चैः वदामि गायामि इति वदतु। वदामि तो अहम् उक्तवान् अस्मि। अहम उच्चैः गायामि। सर्वदा दीपकः नीचैः वदति। अत्र सर्वदा एतस्य प्रयोगः करणीयः। सर्वे एकवारं न। मयूरः उच्चैः न वदति, सिंहः उच्चैः गर्जति। अहम उच्चैः कोलाहलं करोमि। उत्तमम्। अहम नीचैः पाठं करोमि। उत्तमम्। सर्वस्य शब्दस्यार्थं वदतु भवान् एकवारम्। अर्थं प्रश्नः अस्ति, शब्द प्रश्नः करणीयः अस्ति, अतः वाक्यानि तथा उच्चारितानि। शब्दस्यार्थम् अर्थः नास्ति, अर्थः इति प्रश्नः अस्ति। एतावत्पर्यन्तम् एतानि वाक्यानि उक्तानि, भवान् इदानीं पर्यन्तम् अर्थं न ज्ञातवान्। वलं जलम अधः पतति। भवान् उच्चैः गच्छति, अहं नीचैः वदामि। ज्येष्ठाः मन्दं शृण्वन्ति, नीचैः न। ज्येष्ठाः मन्दं शृण्वन्ति। उच्चैः नीचैः शीघ्रं मंदम, शीघ्रं मंदम उच्चैः नीचैः। भवान् कथम अस्ति? सम्यक्। इति सम्यक् इति पदस्य प्रयोगः करणीयः वाक्ये। सम्यक्। गायकः सम्यक् गायति। धावता सम्यक् धावति। क्रीडकः सम्यक् क्रीडति। बालकः सम्यक् पठति। आन्यः सम्यक् अस्ति। वायुः सम्यक् वहति। वृष्टिः सम्यक् भवति। वायुयान चालकः सम्यक् चालयति। छात्रः सम्यक् पठति। सुजीतः सम्यक् संचालनं करोति। उत्तमम्। सम्यक्। अहं सेवां करोमि। मम भ्राता अपि सेवां करोति। अपि कर्मकरः मार्जनं करोति। कर्मकरः कर्मकरी अपि मार्जनं करोति। अपि इदानीम् अपि शब्द पदं योजयित्वा वाक्यं रचयतु। वदतु। अहं संस्कृतं पठामि। मम भगिनी अपि संस्कृतं पठति। वदन्तु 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 शीघ्रं।
अपि इति अव्ययं योजयित्वा वाक्यं रचयतु। मम दाता सम्यक् पाठयति। अपि सम्यक् तु जातम्, अपि इति योजयित्वा भोजने लवणम् अपि आवश्यकम्। वने मृगापि सन्ति। नहीं, अपि मृगापि इतोपि किम्? मृगः अस्ति, व्याघ्रः अपि अस्ति। जीवने जलम् अपि आवश्यकम् अस्ति। हाँ, जीवने जलम् अपि आवश्यकम् अस्ति। द्विचक्रिकायापि वायु नहीं, अहं द्विचक्रिकायाः कारयानस्य द्विचक्रिकायाः स्वामी, कारयानस्यापि स्वामी। छात्रः न पठति, छात्रा अपि न पठन्ति। न अपि शिक्षकाः पाठयति, शिक्षिकाः अपि पाठयति। शिक्षिका अपि पाठयति। शिक्षिका, शिक्षकः, शिक्षिका। अत्र अस्ति कोशः इति लिखितमस्ति, पत्रम् इति अस्ति। पत्रं, लेखनी, धनं, चित्रं। कोशः अस्ति, धनमपि अस्ति। उत्तमम्। कोशे लेखनी अपि अस्ति। स्यूते चित्रमपि अस्ति। पेटिकायां पत्रम् अपि अस्ति। आम्, जलम् आवश्यकम् अस्तु, ददातु। धनम् आवश्यकम् अस्तु, ददातु। अतः अस्तु, अस्तु इति पदस्य प्रयोगः करणीयः। स्वीकार्यता अस्ति इति तस्य अर्थः। कोऽपि पृच्छति, आम् तत् स्वीकार्यम् अस्ति, अतः अस्तु इति पदस्य प्रयोगः करणीयः। चलचित्रं पश्यति, अस्तु दर्शयतु। भवन्तः वाक्यानि रचयन्तु। भवान् क्रीडति, अस्तु क्रीडतु। न, अस्तु नहीं, भवान् क्रीडति, क्रीडति, तत्र किम्? अस्तु क्रीडतु। क्रीडामि, क्रीडामि। हाँ। कोशे धनम् अस्ति तर्हि ददातु। तर्हि न, अस्तु, अस्तु इति प्रयोगः करणीयः। स्वीकरोतु, अस्तु स्वीकरोमि। गायतु, अस्तु गायामि। पठतु, अस्तु पठामि। तस्य अग्रे पृष्ठे अपि पदानि
पठतु अस्तु अहम पठामि। तो अन्य पदानि अपि योजनीयानि वाक्यं पूर्णं करणीयम्। गच्छतु अहं गच्छामि। आम्। भवान् धावतु अस्तु अहं धावामि। इदानीं शृणोतु। ईश्वरः कुत्र अस्ति? अहं न जानामि। प्रश्नः अस्ति ईश्वरः कुत्र अस्ति? उत्तरमस्ति अहं न जानामि। भवान् गायति किम्? अहं न गायामि। प्रश्नः करणीयः। इदानीम् एते सर्वे क्रमेण प्रश्नं कुर्युः। एते सर्वे उत्तराणि वदेयुः। न जानामि इति वक्तव्यम् अथवा न जानाति इति वक्तव्यम्। भवान् क्रीडति न जानामि। भवान् नृत्यति न अहं न जानामि इति उत्तरं वक्तव्यम्। प्रश्नः इतः भवेत्, उत्तरम् इतः भवेत्। उत्थाय प्रश्नः करणीयः, उत्थाय उत्तरं दातव्यम्। भवान् भोजनं खादति। तत्र न जानामि इति कथं वदिष्यति? तादृशः प्रश्नः भवेत् यस्य उत्तरं न जानामि इति भवेत्। भवान् संभाषणं जानाति? संभाषण आंग्लभाषां जानाति? न जानामि। यदि संबोधनं करणीयमस्ति कस्मै अपि तो किं वक्तव्यम्? अत्र तु बहु प्रचलनमस्ति सर् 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 सर्वे वदन्ति। संस्कृते कथं वक्तव्यम्? श्रीमन्। श्रीमान् इति प्रथमा विभक्ति एकवचनं। संबोधने श्रीमन्। भोः इति मित्रमस्ति चेत् भोः। महिला अस्ति चेत् मान्ये। मान्ये। भगिनी। भगिनी। भगिनीन। भगिनी। भगिनी। हे मित्र इति संबोधनम् उपयुज्य वाक्यं वदन्तु। संबोधनानि क्रमशः एकमेकम् उच्चार्य वाक्यं रचयतु। संबोधनं कस्मै? श्रीमन् कुत्र गच्छति भवान्? श्रीमान्। श्रीमान् कुत्र गच्छति? यदि नहीं संबोधनं कुत्र? श्रीमन् किं करोति? किं करोति? हे मित्र मम गृहम् आगच्छतु। श्रीमन् कुत्र गच्छति? अहम् आज्ञापयामि तदा आम् श्रीमन् इति वक्तव्यम्। भवान् कार्यं कृत्वा दर्शयतु। आम् श्रीमन्। श्रीमन् आम् दर्शयामि। यत्र सर् इति योजयन्ति तत्र श्रीमन् वक्तव्यम्।
तु वाक्यं वदन्तु वाक्यम् अद्य सर्वैः त्रीणि वाक्यानि वक्तव्यानि तृतीयं दिनमस्ति अतः वाक्यत्रयं वक्तव्यं प्रत्येकेन अहम् आदौ सुभाषितं वदामि अनन्तरं कथां वदामि अनन्तरम् अवशिष्टसमये सर्वैः क्रमेण वाक्यत्रयं वक्तव्यम् अतः विचिन्त्य इदानीमेव चिन्तनं कुर्वन्तु एतावत्पर्यन्तं यत्किमपि पाठितं तस्य आधारेण दीर्घं न लघुवाक्यं सर्वदा लघुवाक्यानि भवन्ति चेत् दोषाः न्यूनाः दीर्घं कर्तुं प्रयत्नः भवति चेत् दोषाः भवन्ति अतः वाक्ये अनिवार्यं किं क्रियापदम् अनन्तरं कर्ता अनन्तरं कर्म अथवा अव्ययपदानि इदानीं पाठितानि मया कदा कति अथवा अपि इत्यादि इत्यादि तानि तत्र तु प्रत्ययः नास्ति अतः रूपाणि स्मर्तव्यानि इति नास्ति अतः तेषां प्रयोगः सर्वथा शक्यः यथा शीघ्रं मन्दम् अव्ययाः सन्ति तत्र रूपाणि न सन्ति उच्चैः नीचैः शनैः शनैः तत्तु न पाठितं किन्तु शक्यते तो एतानि अव्ययपदानि तत्र रूपाणि स्मर्तव्यानि इति नास्ति बहु सरलतया तेषां प्रयोगः शक्यते अतः क्रियापदम् अव्ययः कर्ता आवश्यकं चेत् कर्म द्वितीया विभक्ति पाठिता अस्ति अतः द्वितीया विभक्तेः उपयोगः कर्तव्यः कर्म इति स्थाने अतः त्रीणि वाक्यानि सर्वैः चिन्तयित्वा अनन्तरं वक्तव्यानि सन्ति श्वः 4 वाक्यानि प्रतिदिनम् एकमेकं वाक्यं वर्धितं भविष्यति तो अद्यतनं सुभाषितम् सप्तमी विभक्तेः सुभाषितम् शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे सज्जना हि सर्वत्र सज्जना नहि सर्वत्र चंदनं न वने वने शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे सज्जना नहि सर्वत्र चंदनं न वने वने अर्थः स्पष्टः अस्ति शैलः इत्युक्ते पर्वतः प्रतिपर्वतं माणिक्यम् इत्युक्ते मूल्यवान् रत्नानि न प्राप्यन्ते कुत्रचित् प्राप्यन्ते यथा जम्मू प्रदेशे डोडा इति जनपदे किश्तवाड़ इति तहसील अस्ति तत्र पर्वते नीलं प्राप्यते किन्तु सर्वत्र न एकस्मिन् पर्वते एव अतः शैले शैले सर्वेषु पर्वतेषु न गजस्य अत्र शृङ्गारः अस्ति मौक्तिकम् किन्तु सर्वे गजाः शृङ्गारयुक्ताः न भवन्ति एकः कदाचित् अपवादरूपेण इन्द्रस्य ऐरावतः स्यात् तथैव सज्जनाः सर्वत्र न दृश्यन्ते कुत्रचित् भवन्ति अधिकाः तु दुष्टाः एव चन्दनं न वने वने
भारते चन्दनं कुत्र प्राप्यते? आधिक्येन तमिलनाडु कर्णाटकयोः सीमायाः उपरि वनमस्ति। तत्र कः आसीत् चन्दनचोरः? वीरप्पनः। अतः चित्रमाध्यमेन पुष्पा चन्दनं न वने वने, तत्रैव चन्दनम् अस्ति, अन्यत्र न प्राप्यते। द्वितीयमस्ति सप्तमी विभक्तेः सुभाषितम्। मातृवत्परदारेषु परद्रव्येषु लोष्ठवत् आत्मवत् सर्वभूतेषु यः पश्यति स पंडितः। अतः पंडितस्य व्याख्या अत्र अस्ति। वृथा सर्वे सर्वेभ्यः पंडितः पंडितः इति वदन्ति। मातृवत्परदारेषु परद्रव्येषु लोष्ठवत् आत्मवत् सर्वभूतेषु यः पश्यति स पंडितः। भवति न उच्चारयति? मातृवत् इत्युक्ते माता समा। परदारा, पर इत्युक्ते अपर, दारा इत्युक्ते पत्नी। अपरस्य पत्नी माता समाना इति यः पश्यति। परद्रव्येषु लोष्ठवत्। परद्रव्यम् अन्यस्य धनम्। लोष्ठवत् इत्युक्ते मृत्तिका समानम्। परस्पर वार्ता नास्ति। अत्र पश्यतु, परस्पर वार्ता नास्ति। लोष्ठवत् इत्युक्ते मृत्तिका समानम्। परद्रव्यम् अन्यस्य धनम्। आत्मवत् सर्वभूतेषु। भूताः इत्युक्ते पिशाचाः न, जीवाः। तो सर्वे एकेपि जीवन्ति। तत्र मनुष्याः अपि पक्षिणः अपि पशवः अपि अतः एकेपि जीवन्ति। ते सर्वे आत्मवत् स्वसमानाः। अतः आत्मवत् यः पश्यति सः पंडितः। अतः पंडितस्य स्पष्टवाक्या अस्ति। पुनः एकवारम् उच्चारयन्तु। मातृवत्परदारेषु परद्रव्येषु लोष्ठवत् आत्मवत् सर्वभूतेषु यः पश्यति स पंडितः। कश्चन ग्रामः अस्ति। ग्रामे एका वृद्धा महिला अस्ति। देशः यूक्रेन इति। यूक्रेन देशे ग्रामः। महिला ग्रामं प्रति कश्चन नेता आगच्छति। सः भाषणं ददाति। भाषणे वदति देशरक्षार्थं युवकाः सैन्यं प्रति गच्छेयुः। राष्ट्रस्य उपरि संकटम् अस्ति। अतः संकट निवारणाय युवकाः सर्वे सैनिकाः भवन्तु
इति तेतः आह्वानं करोति। वृद्धा ज्येष्ठपुत्रम् आह्वयति, वदति भवान् सैनिकः भवतु, यत् कार्यं कुर्वन् अस्ति तत् त्यजतु, देशस्य आवश्यकता अस्ति। सः मातुः आज्ञां पालयति, सेनायां प्रविशति, युद्धार्थं गच्छति, युद्धे तस्य मृत्युः भवति। वार्ता ग्रामं प्रति आगच्छति, माता शृणोति, द्वितीयं पुत्रम् आह्वयति, आज्ञापयति, भवानपि देशरक्षार्थं सेनां प्रविशतु। सोऽपि आज्ञाधारकः, अतः मातुः आज्ञां प्राप्य सोऽपि सैनिकः भवति। सोऽपि युद्धरतः सन् मृत्युं प्राप्नोति। वार्ता ग्रामं प्रति आगच्छति, माता तृतीयं पुत्रम् आह्वयति, तृतीयः पुत्रः अपि आज्ञां प्राप्य सैनिकः भवति, सोऽपि मरणं प्राप्नोति। तदा सः चतुर्थं पुत्रम् आह्वयति। ग्रामीणाः एकत्रिताः भवन्ति, वदन्ति भवती किमर्थं चतुर्थं पुत्रमपि प्रेषयितुं सिद्धा? भवत्याः अन्यः कोऽपि नास्ति, अतः वृद्धापकाले भवत्याः परिपोषणं कर्तुम् एकः पुत्रः तु अनिवार्यः। अलं तावत् त्रयः पुत्राः तु देशकार्यार्थं मृत्युं प्राप्तवन्तः, तावत् पर्याप्तं, चतुर्थं किमर्थं प्रेषयितुं सिद्धा? सा न शृणोति। सा चतुर्थं पुत्रमपि आदेशं ददाति। सोऽपि युद्धरतः भूत्वा दिवंगतः भवति। अनन्तरं यदा वार्ता आगच्छति तदा सा वृद्धा रोदनम् आरब्धवती। ग्रामीणाः एकत्रिताः भूत्वा वदन्ति अस्माभिः तु पूर्वमेव उक्तमासीत् चतुर्थं पुत्रं मा प्रेषयतु, इदानीं रोदनं कृत्वा को लाभः? तदा सा उक्तवती मम चत्वारः पुत्राः मृताः इति कारणेन अहं रोदनं न करोमि, मम पंचमः पुत्रः नास्ति सेनां प्रेषयितुम्, अतः मम दुःखम्। यदि पंचमः पुत्रः अभविष्यत् तर्हि सोऽपि देशस्य रक्षणार्थम् अगमिष्यति। तादृशी माता सर्वत्र भवेत् इति इच्छा। इदानीं 10 मिनिट् सन्ति। 10 जनानां तु वाक्यानि तु भविष्यन्ति। अतः यस्य सिद्धता अस्ति सः उत्थाय वाक्यत्रयं वदेत्। वदन्तु। कोऽपि न उत्तिष्ठति? हाँ, अत्र आगच्छतु, उपरि आरोहणं करोतु, तेन मुखं तत्र करोतु। एतत् फलम् अस्ति। हाँ, एतत् फलम् अस्ति। हाँ, एकं वाक्यं। द्वितीयं तत् कृष्णफलम् अस्ति।
फलम मधुरम अस्ति। फलं मधुरम् अस्ति। आगच्छन्तु शीघ्रं शीघ्रम्। उत्थाय ततः एव वदन्तु। अहम इतः वदामि, भवन्तः ततः वदन्तु। इतः ततः एतस्य प्रयोगं कुर्वन्तु। अहम इतः तिष्ठामि। न सिंहः वनतः उच्चरवं करोति, भवान् इतः प्रत्युत्तरं वदतु। सः वनतः गर्जति, भवान् इतः प्रत्युत्तरं ददातु। ततः इतः आसन्दः अस्ति। न अत्र आसन्दः अस्ति, इतः न। अत्र तत्र न पृच्छामि, इतः ततः। इतः परं भाषणं मास्तु। ततः कुक्कुरः भषति। गृहतः श्वानाः आगच्छन्ति। इतः मम मित्राः मित्राणि सन्ति। इतः न अत्र सन्ति। इतः ततः गृहे मम गृहे मम मातुः अस्ति। मंदिरतः चन्दनम् आनयतु। इतः काष्ठं नयतु, चन्दनकाष्ठं नयतु, मंदिरतः चन्दनम् आनयतु। विद्यालये छात्राः न सन्ति। छात्राः आनयतु। न इतः ततः। अहम वैद्यशालातः आनयिष्यामि। नहीं, तत्सर्वं न। विद्यालयतः पुस्तकम् आनयतु। नहीं, इतः लेखनीं नयतु, आपणतः मशीं पूरयतु। मम पिता गृहतः दूरवाणीं करोति, अहम इतः उत्तरं ददामि। उत्तमम् उत्तमम्। भवान् ततः सम्भाषणं पाठयेत्। अग्रे द्वितीयं वाक्यं वदतु। अहम् इतः शृणोमि। हाँ, अद्य महिलागणः किमपि न वदति। अन्याः तिस्रः कुत्र गतवत्यः? हाँ, त्रीणि वाक्यानि वक्तव्यानि इदानीं सन्ति। मिनिट् त्रयमस्ति, त्रयः वक्तुं शक्नुवन्ति। त्रीणि वाक्यानि इतः इत्यादि इत्यादि न, कानि अपि वाक्यानि एतावत्पर्यन्तं यत् पाठितं। हाँ, सः पाठं पठति, हाँ, त्वं कार्यं करोषि। नहीं, त्वं न पाठितं मया। हाँ, त्वं कार्यं करोषि। अरे तं न पाठितं मया। सः विद्यालयं गच्छति। हाँ, सः भोजनं करोति। हाँ, अद्य
वदन्तु शीघ्रं शीघ्रं। एतावत् कठिनमस्ति वा? अद्य त्रयोदशी तिथिः। त्रयोदश्यां किं करणीयम्? अद्य पूजां करोमि। हाँ, श्वः चतुर्दशी तिथिः अस्ति। अस्ति। हाँ, इदानीम् एषा बालिका वाक्यत्रयम् उक्तवती। चायं पिबति किम् आवश्यकं नास्ति पुनः आगच्छन्तु। हाँ, क्रमेण क्रमेण शनै शनै वदतु पूर्णं पूर्णं वाक्यं। चायं पिबति किम् हाँ, आवश्यकं नास्ति। आवश्यकं नास्ति, कृपया मा ददातु। पुनः आगच्छन्तु। पुनः आगच्छतु। मम उपरि व्यजनम् अस्ति। मम अग्रतः बालिका अस्ति। मम अग्रतः। अग्रतः। मम दक्षिणतः रामानुजः, मम वामतः मयङ्कः, मम पृष्ठतः मम मित्रः। मित्रं। मित्रः इति उच्यते चेत् सूर्यस्य नाम अस्ति। मित्रम् इति वक्तव्यम्। अद्य दिवसस्य हार्दिकभाषया अद्य दिनं पञ्चाङ्गं न पठामि। आम्। यः प्रतिदिनं पठति सः लुप्तः। अन्वेषयतु कुत्र गतः। सरलानि वाक्यानि वक्तव्यानि। अहम् अद्य गीतं पठामि, कथां श्रावयामि, भोजनं करोमि। सरलानि वाक्यानि, त्रीणि वाक्यानि वक्तव्यानि। रामानुजः अत्रैव अस्ति। रामानुजः अत्रैव अस्ति। छात्राः अत्रैव सन्ति। रामानुजः पाठं न पठति। फलानि कुत्र सन्ति? फलानि अत्रैव सन्ति। विद्यालये अहं गच्छामि। उत्तमं। सरलमस्ति, वाक्यत्रयं कठिनं नास्ति। तु श्वः वाक्यचतुष्टयं वक्तव्यम्। अद्य समयः समाप्तः। श्वः पुनः यैः एतावत्पर्यन्तं किमपि न उच्चारितं तैः वाक्यानि वक्तव्यानि। ये प्रतिवारम् उत्थाय वदन्ति तैः न वक्तव्यम्। इदानीं शान्तिमन्त्रः भविष्यति, अनन्तरं गच्छन्ति। सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। धन्यवादः। पुनर्मिलामः।